क्षरसमाप्तायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। Yes. इंद्रियलिंग इति उदादेवात्माभ्यः तदस्य अस्ति अस्मिन् इति तत् सूत्रम् अस्माभिः ह्यः आरब्धं, परन्तु अहम् उक्तवान् पुनः अद्य वदामि इति। मधु प्रत्ययविधायकं सूत्रम्। वस्तुतः तस्य नाम्ना एतत् प्रकरणम् अस्ति, मत्वर्थीय प्रकरणम् इति। 7894 अस्तु। तदस्य अस्ति अस्मिन् इति मतुप्। तत्र तदस्य अस्ति इति तदस्मिन् अस्ति इति विग्रहे अस्ति समानाधिकरणात् वर्तमानार्थः यदा सत्तार्थः तदेव अस्ति समानाधिकरणात् प्रथमान्तात् अस्य अस्मिन् इति च अर्थे मतुप् स्यात् इत्यर्थः। इति मनोरमायां तस्य सूत्रस्य विवरणं दत्तमस्ति। कथमस्ति? तदस्य अस्ति इति अर्थः। तदस्य अस्ति, यदा बुद्धिः अस्य अस्ति इत्यादिकं वयं वदामः, तदिति प्रथमार्थं दर्शयति। तदस्य अस्ति इति, बुद्धिः अस्य अस्ति इति, धनमस्य अस्ति इति एतादृशं तदस्य अस्ति इति। तदस्मिन् अस्ति इति तदपि अस्ति। तदस्मिन् अस्ति इति तदर्थमपि तादृशार्थे यदा अस्मिन् यदा तस्य रूपवान् इति अर्थात् रूपः अस्मिन् अस्ति इति रूपवान्, गुणवान्, गुणः अस्मिन् अस्ति इति गुणवान् इत्यादि। गुणवान् कश्च वीर्यवान् इति यदा वीर्यवान् इत्यादि शब्दाः भवन्तः यदा कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च इति अस्ति खलु वाल्मीकिरामायणे। वाल्मीकिरामायणे अस्ति खलु कोऽन्वस्मिन् साम्प्रतं गुणवान् कश्च वीर्यवान् इत्यादि प्रयोगः। तदस्य अस्ति इति तदस्मिन् अस्ति इति विग्रहे अस्ति समानाधिकरणात् प्रथमान्तात् अस्य अस्मिन् इति च अर्थे, अस्य इत्यर्थे अस्मिन् इति च अर्थे मतुप् स्यात् इत्यर्थः इति सूत्रार्थः। एतत् अत्यन्तम् एकं महत्त्वपूर्णं सूत्रमस्ति। मत्वर्थीय अनन्तरं केवलम् एतत् न, मत्वर्थप्रत्ययाः अन्येपि सन्ति। अनन्तरं मतुप् इति प्रत्ययस्य अर्थाः के भवन्ति इत्यपि तत्र विधीयन्ते अग्रे। तर्हि एतस्य सूत्रार्थः इति तत्र इत्यर्थः। उपौवितौ मतुप् इत्यत्र उपौवितौ इत्युक्ते उकारः इत्सप्ञकः, पकारः इत्सप्ञकः। मत् इति तत्र अवशिष्यते, मत् इति शब्दः विषयविशेषलाभार्थः। तत्र विषयविशेषः भवति। तत्र के विषयाः तत्र भवन्ति इति तत्र सामान्यमेकम् उदाहरणं तत्र उक्तं, गोमान् इति। तदनन्तरं पुनः भिन्नभिन्नार्थेषु मतुप् प्रत्ययः भवति। तद् तत्र श्लोकवार्तिकेन तस्य विवरणं क्रियते। प्रथमं तु तद्वयं उदाहरणं पश्यामः। गावः अस्याम् अस्मिन् वा सन्ति इति गोमान् इति। गोमान् इति प्रयोगः। गोमान् इत्युक्ते किमस्ति? यस्य समीपं गावः सन्ति अथवा वृषभाः सन्ति, तत्र गावः अस्याः
गावः अस्य अस्ति इति सन्ति वा इत्यर्थे वा गावः अस्मिन् सन्ति इत्यर्थे वा गोमान् इति शब्दः भवति गोमान् इति गोयुक्तः इत्यर्थः तत्र गोशब्दात् मतुप् प्रत्ययः भवति गोशब्दात् मतुप् प्रत्ययः भवति मतुप् प्रत्ययः भवति चेत् गोमत् इति भवति उपौ इतौ इति उक्तम् उपौ इतौ इति उक्तं तेन कारणेन उकारः इत्संज्ञकः अनन्तरं पकारः अपि इत्संज्ञकः तर्हि उपवितौ तर्हि अवशिष्यते मत् मत् तर्हि गोमत् इति शब्दः भवति गोमत् इति शब्दः भवति चेत् प्रथम एकवचने पुनः गोमत् सु इति भवति गोमत् सु इति भवति चेत् नुमागमः भवति उपदा दीर्घः भवति तकारान्त प्रक्रिया यद् अस्ति तत् करणीयं गोमान् गोमन्तौ गोमन्तः इति सिद्धरूपं भवति बुद्धिमान् बुद्धिमन्तौ बुद्धिमन्तः इव तर्हि एवं प्रक्रिया तु इतः पूर्वमपि वयं दृष्टवन्तः प्रथम एकवचने गोमान् इति रूपम् गोमत् भवति नुमागमः भवति उपदा दीर्घः भवति गोमान्त् सु इति भवति संयोगान्तस्य लोपः भवति गोमान् इति भवति तदनन्तरं पुनः अल्ङ्याभ्यो दीर्घसुदिस्य प्रक्तं खलु इति सूत्रेण तत्र सुप्रत्ययस्य लोपः भवति तर्हि एवं गोमान् इति रूपम् तर्हि अयं कस्मिन् कस्मिन् अर्थे एतस्य प्रयोगः भवति इति विषये अपि तत्र उक्तमस्ति भूमनिन्दा प्रशंसासु नित्ययोगेति शायने संसर्गे अस्ति विवक्षायां भवन्ति मधुपादयः इति श्लोकवार्तिकम् भूमनिन्दा प्रशंसासु भूम अर्थे निन्दा निन्दार्थे निन्दार्थे भी मतु प्रत्ययः भवति अनन्तरं पुनः किमस्ति भूमा निन्दा यदा प्रशंसा अर्थात् तस्य धनवान् इति उदाहरणं धनवान् धनवान् भूमार्थे अस्ति तस्य प्रशंसार्थकः शब्दः सः धनवान् अस्ति इति यदा अपरं यदा तत्र मनोरमायां भिन्नभिन्नशब्दाः तत्र निन्दायां ककुदावर्तिनी कन्या तस्य चलने काचित् समस्या अस्ति तस्य या किञ्चित् एवं चलितुं कष्टमस्ति तर्हि सा ककुदावर्तिनी कन्या इति तत्र अन्यत् तत्र एवं निन्दार्थे भवति अनन्तरं पुनः किमस्ति प्रशंसायां रूपवान् नित्ययोगे क्षीरिणी वृक्षाः नित्ययोगः सर्वदा तेन सह सम्बन्धः भवति क्षीरिणी वृक्षाः भवन्ति खलु केचन वृक्षाः एवं सन्ति तत् कर्तयति चेत् ततः एवं दुग्धमिव द्रवः निर्गच्छति तत् क्षीरिणः इति उच्यन्ते क्षीरिणः वृक्षाः क्षीरिणः रब्बर् इति वृक्षः भवति रब्बर् वृक्षः तदेवं कर्तयति चेत् ततः एवं क्षीर इव निर्गच्छति एवं बहवः वृक्षाः सन्ति तादृशाः ततः एवं शुभ्रवर्णस्य श्वेतवर्णस्य स्रवः निर्गच्छति तर्हि तत् क्षीरिणः इति उच्यन्ते नित्ययोगे अतिशायने अस्ति उदरिणी कन्या इति प्रयोगः तत्र दत्तः अस्ति अतिशायने उदरिणी कन्या अनुदरा कन्या इति अर्थात् उदरिणी कन्या इत्युक्ते अतिशायनमस्ति अत्यन्त न्यून उदरा अस्ति सा अस्ति इत्यर्थः संबंधी इति अर्थे संबंधार्थे अपि भवति संसर्गः संबन्धः नाम संसर्गे दण्डी इति शब्दः दण्डः अस्य अस्ति अस्मिन् अस्ति इति सर्वदा भवति दण्डः तेन सह तर्हि सः दण्डी भवति दण्डी इति उदाहरणं तस्य अर्थात् संसर्गे दण्डी दण्डी छत्री इत्यादिकं भवति तद् सर्वदा छत्रं स्वीकृत्य सः चलति चेत् छत्री इति प्रयोगः भवति सर्वदा छत्रम् अस्य अस्ति इति छत्रम् अस्मिन् अस्ति इति छत्री तदनन्तरं पुनः किमस्ति संसर्गे अस्ति विवक्षायाम् इत्युक्ते यदा अस्ति इति केवलम् अस्ति इति दर्शयति तत्र अस्तिमान् इति दर्शयति तत्र अव्ययः अस्ति तत्र अस्ति इति शब्दः वस्तुतः अस्ति इति अस्माकम् असुधातोः लटि प्रथमपुरुषे एकवचन अस्ति नास्ति तद् तत्र अस्तिमान् इत्यत्र
अस्ति इति वस्तुतः अव्ययमस्ति, विभक्त्यर्थक अव्ययमस्ति तत्, विभक्तिप्रतिरूपक अव्ययमस्ति तद् सत्ता इत्यर्थे अस्तिमान् इति, वर्तमानः इत्यर्थे अस्तिमान् इति प्रयोगः भवति। अस्ति विवक्षायाम् एवं मधुपादयः भवन्ति। कस्मिन्? भूम नाम प्रशंसा, भूम नाम स्तुति, बहुत्वं, स्तुति नास्ति, भूमा नाम बहुत्वम्, अर्थात् तत्र आधिक्यं दर्शयति, बहुत्वम्। अनन्तरं भूमा, निन्दा, प्रशंसा, नित्ययोगः, अतिशायने, संसर्गे, अस्ति विवक्षायां च मधुपादयः प्रत्ययाः भवन्ति, मत्वर्थीयाः प्रत्ययाः। केवलं मधुप् इति न, अन्येपि प्रत्ययाः सन्ति एतस्मिन् अर्थे, ते सर्वे प्रत्ययाः भवन्ति इत्यर्थः। तदस्य अस्ति अस्मिन् इति मतुप् इति। भूमनिन्दा प्रशंसासु नित्ययोगे दिशायने संसर्गे अस्ति विवक्षायां भवन्ति मधुपादयः इति तस्य श्लोकस्य आशयः। अग्रे रसादिभ्यश्च इति अग्रिमं सूत्रम्। रसादिभ्यश्च इति अग्रिमं गणः अस्ति। रसादिभ्यः इति गणः अस्ति। गणे पठितशब्देभ्यः, रसादिगणपठितशब्देभ्यः किं भवति? तत्र रस रूप वर्ण गंध स्पर्श शब्द स्नेह भाव इत्यादि रसादि, रस रूप रस गंध स्पर्श इत्यादिकम् अस्ति खलु। तर्क संग्रहे अस्माभिः पठितं स्यात्। तत्र बहवः शब्दाः आगताः सन्ति। रसादिभ्यः च मतुप् प्रत्ययः स्यात्। पूर्वोक्त विषयेषु रसादिगणपठितशब्देभ्यः मतुप् प्रत्ययः भवति इत्यर्थः। मतुप् प्रत्ययः भवति इत्यर्थः। रसादिगणपठितशब्देभ्यः रसादिभ्यश्च तस्य अस्ति अथवा तदस्ति अस्मिन् इत्यर्थे मतुप् प्रत्ययः स्यात् इत्यर्थः। उदाहरणाय प्रथमः शब्दः दत्तः अस्ति रसवान् इति। प्रथमः शब्दः रसवान् इति अस्ति। रसवान् इत्युक्ते किमस्ति? तत्र किञ्चित् अस्माभिः चिन्तनीयमस्ति। रसवान् इति शब्दः अस्ति, तर्हि कथं प्रक्रिया भवति? रसः अस्य अथवा रसः अस्मिन् अस्ति, रसः अस्य अस्मिन् वा अस्ति इत्यर्थे रसशब्दात् मतुप् प्रत्ययः, रसशब्दात् मतुप् प्रत्ययः रसमत् इति भवति। रसमत् तत्र एकं सूत्रं द्रष्टव्यमस्ति। एतत् सूत्रं पश्यतु। तत्र कश्चन नियमः अस्ति। मादुबधायाश्च मतोर्वो अयवादिभ्यः इति एतत् सूत्रं किञ्चित् पश्यामः, तदनन्तरं पुनः तत्र गच्छामः। मात् उबधायाः च मतोः वः अयवादिभ्यः इति पदच्छेदः। मात् उपधायाः च मतोः वः अयवादिभ्यः इति पदच्छेदः। अयवादिभ्यः इति उक्तम्। यवादिगणः अस्ति, यवादिगणः अस्ति। तत्र यवादिगणेभ्यः गणशपठितशब्देभ्यः भिन्नाः अयवादिभ्यः इति।
अयवादिभ्यः इति। अर्थात् तान् त्यक्त्वा यवादि वर्जात् इत्यर्थः। यवादिगणपठितशब्देभ्यः वर्जात् परस्य मतोः मस्य वः स्यात्। तत्र कथमस्ति? मवर्णान्तात्, मवर्ण अवर्णान्तात्, मवर्ण अवर्ण उपधात् च यवादिवर्जात् परस्य मतोः। यवादिगणपठितशब्दान् त्यक्त्वा यस्य अन्ते मवर्णः भवति अथवा यस्य अन्ते अवर्णः भवति, यस्य अन्ते यस्य उपधायाम् अवर्णः भवति, यस्य उपधायाम् अवर्णः भवति, तादृशेभ्यः उपवर्णाच्च मतोः मकारस्य वकारादेशः स्यात् इत्यर्थः। मकारस्य स्थाने वकारादेशः भवति इत्यर्थः। यदा तत्र यदा पश्यामः वयं यदा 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 रसमत् इति शब्दः भवति, रसमत् इति शब्दः, अत्र एतस्यैव उदाहरणं पश्यामः। तत्र पश्यतु, किं वान् इति एकम् उदाहरणं दत्तमस्ति। किं वान् इति उदाहरणं दत्तमस्ति। किम् अस्य अस्ति इत्यर्थे किं मत् इति शब्दः। किं मत्, किम् इति शब्दात् मत्। तत्र कथमस्ति इति पश्यतु। तत्र किम् इति मकारः अन्ते अस्ति। किम् इति शब्दः तत्र मकारः अन्ते अस्ति किम्। तदनन्तरं मत् प्रत्ययः, तर्हि तस्य मत् प्रत्ययस्य मकारस्य वकारादेशः, कारण तत्र मवर्णान्त अस्ति। एवम् अवर्णान्त भवति चेदपि भवति। ज्ञानवान् इत्यत्र पश्यतु, ज्ञानवान् इत्यत्र ज्ञानशब्दः, ज्ञानशब्दात् मत्, ज्ञानशब्दात् मत् भवति चेत् तत्र अकारान्तः भवति। तदनन्तरं पुनः विद्यावान् भवति, लक्ष्मी, एवं तत्र वयं समयानुसारं पश्यामः। तर्हि एवं रसवान् इत्यत्र किमस्ति? रसवान् इत्यत्र किं? रस इति शब्दः, रस इति मत् प्रत्ययः, रसमत् इति जातं। तत्रापि एवमस्ति, रस इति अकारान्तशब्दः, रस इति अकारान्तात् मत् प्रत्ययः, अकारान्तात् मत् प्रत्ययः भवति चेत् किम् उक्तं? मवर्णात् अवर्ण, मवर्णान्तात् अवर्णान्तात्, मवर्ण उपधात् अवर्ण उपधात् च यवादिवर्जात् परस्य मतोः मस्य वः स्यात् इति उक्तम्। तर्हि अत्र अस्माकं हस्ते रसवान् इति अस्ति, रसशब्दः अस्ति। पश्यतु, रस मत् अस्ति। तर्हि रस इति अकारान्तशब्दः अस्ति, अकारान्तप्रातिपदिकमस्ति रस। तर्हि अकारान्तप्रातिपदिकमस्ति चेत् तदनन्तरं यः मत्प्रत्ययः, तस्य मत्प्रत्ययस्य मकारस्य स्थाने वकारादेशः। तर्हि किं भवति? रसमत् इत्यस्य स्थाने पुनः रसवत् इति भवति, मकारस्य वकारादेशः। रसवत् इति भवति, रसमत् इत्यस्य स्थाने रसवत् इति भवति। मादुबधायाश्च मतोर्वो अयवादिभ्यः इति सूत्रेण। तर्हि पुनः प्रथम एकवचने सुप्रत्ययादिकं भूत्वा नुमागमः उपधा दीर्घः संयोगान्तस्य लोपः एतत् सर्वं भूत्वा रसवान् इति रूपं भवति। तत्र रसवान्, रसः अस्य अस्मिन् वा अस्ति इत्यर्थे रसवान् इति रूपं भवति। अग्रे अग्रिमम् उदाहरणं रूपवान्। रूपवान् इति शब्दः, रूपवान् इति शब्दः रूपम् अस्य अस्ति अस्मिन् वा इत्यर्थे रूपशब्दात् मतु प्रत्ययः। एवमेव समान प्रक्रिया भवति। एवमेव रूपवान्, रसवान्, वर्णवान्, गन्धवान्, स्पर्शवान्, शब्दवान्, स्नेहवान् इत्यादि इत्यादि उदाहरणानि अस्माभिः द्रष्टव्यानि सन्ति।
तावदेव। तत्र गणसूत्रद्वयम् अस्ति। केवलं तत्र रसादि तत्र एवं नियमः अस्ति, गुणात् इति तत्र एक गणसूत्रम् अस्ति। तस्य आशयः नाम गुणादिति रस गणसूत्रस्य आशयः एवम् अस्ति, गुणवाचक रसादि शब्देभ्यः एव मतुप् प्रत्ययः भवति, अन्यथा न भवति इति तत्र एक नियमः। तमेव गणसूत्रं। पुनः एकाचः इत्यपि अस्ति, एक अपरगणसूत्रमस्ति। तत्रापि एवमस्ति, एकस्वरवर्णयुक्तशब्देभ्यः एव पूर्वनिर्दिष्टमतुप् प्रत्ययः भवति तस्मिन् गणे इति तत्र उभयम् अस्ति। तत्र तेन किं भवति, तदेव विषयद्वयं तत्र पश्यतु, गुणग्रहणं रसादीनां विशेषणम् इति तत्र अस्ति। एकाचः इत्यपि अस्ति। किमस्ति तत्र एकं वाक्यं, तत्र एकः शब्दः दत्तः अस्ति। मम पुस्तके किञ्चित् इङ्क् अधिकं पतितं, तत्र न दृश्यते। कः शब्दः अस्ति? एकाचः इत्यनन्तरं स्ववान् इति अस्ति वा? स्ववान्, स्ववान्, एवम् एवं। स्ववान्। यदा गुणादित्येतद् रसादीनां षण्णां विशेषणम् इत्यर्थः। मनोरमां पश्यतु, गुणादित्येतद् रसादीनां षण्णां विशेषणम् इत्यर्थः। तेन गुणवाचकानामेव येषां ग्रहणात् जलादिवाचकानां रसादिशब्दानां द्रव्यवाचिनां च गन्धादिशब्दानाम् इह न ग्रहणमिति भावः। कारण रस इति शब्दः गुण इत्यर्थेपि अस्ति, रसः जलं, जलम् इत्यर्थे रसशब्दस्य प्रयोगः अस्ति। तत्र गुणः नास्ति, तत्र द्रव्यमस्ति। तर्हि तत्र तु एवं प्रत्ययः न भवति इति, तत्र एतेषां ग्रहणं न भवति इति तस्य आशयः। तेन गुणवाचकानामेव येषां ग्रहणात् जलादिवाचकानां रसादिशब्दानां, जलादिवाचकानां यदा तत्र गुणार्थः नास्ति, रसः इति काव्यरसः इत्यादिकं गुणः अस्ति, परन्तु निम्बूरसः इति वस्तुतः गुणः नास्ति, निम्बूरसः इति द्रव्यमस्ति। तत्र तादृशरसशब्दस्य नास्ति ग्रहणमत्र इति तस्य आशयः। तर्हि एवमस्ति, यदा काव्यरसम् एक ग्लास् काव्यरसमपि ददातु, एक ग्लास् निम्बूरसमपि ददातु इति कोऽपि न वदति। तत्र एवं तर्हि तत्र भावभेदः अस्ति तत्र। अस्तु, द्रव्यवाचिनां च गन्धादिशब्दानाम् इह न ग्रहणम् इति अर्थः। रसिकः नटः, स्पर्शिकं वारी इत्यादि प्रयोगदर्शनात् इदं सूत्रं भाष्ये प्रत्याख्यातम्। अस्तु, त्यजतु। ननु विद्वशब्दात् मधुपि यजादिस्वादिपरत्वाद् भत्वाद् वसोः सम्प्रसारणम् इति। अस्तु, तदा अग्रिमं सूत्रम् अग्रे पश्यामः। गुणग्रहणं रसादीनां विशेषणम्। अस्तु, तावदेव तत्र चिन्तनीयमस्ति। स्ववान् इति एकम् उदाहरणं तत्र दत्तमस्ति। स्वशब्दात् मतुप् भवति। स्वम् अस्ति यस्य हस्ते अस्ति इत्यर्थे, स्वम् अस्य अस्मिन् वा अस्ति इत्यर्थे स्वशब्दात् मतुप् प्रत्ययः। एकाच् विषये तत्र उक्तमस्ति। एकाच् अस्ति खलु, स्व इति एकाच् अस्ति। एकाचः उदाहरणमस्ति, तद् स्ववान् इति। स्ववान् इति एकाचः अपि ग्रहणं करणीयमिति तस्मिन् गणे। एकाच् स्वर, एकस्वरयुक्त शब्दाः भवन्ति, ततः किं करणीयं, ततः अपि मत्प्रत्ययः भवन्ति, मत्वर्थीयप्रत्ययः भवन्ति इति। अस्तु, स्वम् इति धनम् इत्यर्थः। स्वम् अस्य अस्ति इति अथवा स्वम् अस्मिन् अस्ति इति स्ववान्। धनी इत्यर्थः, धनी इत्यर्थः, धनिकः इत्यर्थः। स्ववान् इत्युक्ते धनिकः इत्यर्थः। तसौ मत्वर्थे इति अग्रिमं सूत्रम्। तसौ मत्वर्थे,
भसप्ञा विधायकं सूत्रमस्ति, संज्ञासूत्रमस्ति, तसौ मत्वर्थे इति संज्ञासूत्रमस्ति, भसप्ञा विधायकं सूत्रम्। येन तत्र किं किम् अस्ति तत्र तसौ मत्वर्थे इति अस्ति, तत्र तान्तसान्तो भसप्ञौ स्तः मत्वर्थे प्रत्यये परे इत्यर्थः। यस्य अङ्गस्य प्रातिपदिकस्य कः अन्तः भवति, तान्तः शब्दः भवति अथवा सान्तः शब्दः भवति, तकारान्तः अथवा सकारान्तः शब्दः भवति चेत् तस्य भसप्ञा भवति मत्वर्थे मत्वर्थप्रत्यये परे इत्यर्थः। मत्वर्थप्रत्यये परे, मत्वर्थप्रत्यये परे अस्ति चेत् मत्वर्थप्रत्ययः परे अस्ति चेत् किं भवति, तान्तसान्तौ, तान्तसान्तौ तान्तप्रत्ययः तान्तशब्दः अनन्तरं सान्तशब्दः तकारान्त सकारान्त एतयोः द्वयोः भसप्ञा अस्ति इति विधीयते अत्र। मत्वप्रत्यय मत्व तत्र किं तान्तसान्तौ भसप्ञौ स्तः मत्वर्थे प्रत्यये परे इति। तदनन्तरं तत्र एकं सूत्रं स्मरणार्थम् उक्तं, वसोः सम्प्रसारणम् इति। वसोः सम्प्रसारणम् इति सूत्रम् अस्माभिः पठितमस्ति हलन्तपुल्लिकप्रकरणे इति मन्ये, तेन कारणेन तद् इदानीं वक्तव्यं नास्ति। उदाहरणं तत्र दत्तमस्ति, विदुष्मान् इति उदाहरणं दत्तमस्ति। विदुष्मान् इति उदाहरणं, प्रक्रियां पश्यामः। विदुष्मान् इति उदाहरणं दत्तं। तत्र विद्वान् अस्य अस्मिन् वा अस्ति इति विदुष्मान् इति शब्दः। विद्वान्, विदुष्मान् इति विद्वान् इत्येव अर्थः। तस्मिन् विद्वान् अस्ति अर्थात् तस्मिन् विद्वत्त्वं वर्तते इत्यर्थे विद्वान् अस्य अस्मिन् वा अस्ति इत्यर्थे विदुष्मान् इति शब्दः। तर्हि विद्वस् इति शब्दः, विद्वस्, मत् मत् प्रत्ययः, तर्हि सकारान्तशब्दः अस्ति एषः विद्वस् इति सकारान्तशब्दः। अनन्तरं मत् प्रत्ययः, सान्तशब्दस्य अनेन सूत्रेण तसौ मत्वर्थे इति सूत्रेण भसप्ञा भवति, तर्हि विद्वस् मत् इति भसप्ञा भवति चेत् तत्र किं भवति, पुनः तेन आधारेण वसोः सम्प्रसारणम् इति सूत्रस्य प्रवृत्तिः भवति। वसोः सम्प्रसारणम् इति तत्र भवति। वसोः सम्प्रसारणम् इति सूत्रस्य अर्थः कः? वसवन्तस्य भस्य सम्प्रसारणं स्यात्। वसन्तस्य भस्य वसोः सम्प्रसारणम् इति अस्ति खलु। वसोः सम्प्रसारणम्, वस्वन्तस्य भस्य तदेव, तदर्थमेव भसप्ञा कृता अस्ति अत्र। रैट्, तदर्थमेव भसप्ञा अस्ति तत्र, कारणं वसोः सम्प्रसारणमिति विषयः तु भादिकारे भवति। अस्तु, तर्हि किं भवति, विद्वस् मत् वसोः भसप्ञा अभवत् इति कृत्वा सम्प्रसारणं भवति। सम्प्रसारणं भवति चेत् विद्वस्, तर्हि विद्वस् इत्यस्य मकारस्य किं भवति, उ भवति न, विद् उ अनन्तरं स, विद्वस् अस् अस् इति भवति। किं किम् अभवत्, विद्
अनन्तरम् उ अनन्तरम् अस् वसोः सम्प्रसारणम् इति सूत्रेण सम्प्रसारणाच्च इति सूत्रेण किं भवति पुनः सम्प्रसारण इति च सूत्रेण पूर्वरूपे एकादेशः भवति तर्हि किं भवति सम्प्रसारणाच्च पूर्वरूपम् उ आ मिलित्वा उ इति भवति तर्हि विदुस् इति भवति विदुस् उ आ मिलित्वा उकारः अवशिष्यते न पूर्वरूपे एकादेशः सम्प्रसारणाच्च इति सूत्रेण पूर्वरूपे एकादेशः तर्हि विदुस् मत् सकारस्य शकार मूर्धन्यादेशः विदुष्मत् सकारस्य मूर्धन्यादेशे किं भवति वि इति अभवत् दु अभवत् सकारः अस्ति सकारस्य स्थाने किं भवति विदुष्मत् इति भवति सकारस्य स्थाने मूर्धन्यादेशे विदुष्मत् इति भवति तदनन्तरं प्रथमा एकवचने सुप्रत्यये नुमागमे उपधा दीर्घे संयोगान्तस्य लोपः इत्यादि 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 तर्हि तत्र विदुष्मान् इति रूपं भवति अस्मिन् सन्दर्भे तत्र एकं वार्तिकम् उच्यते गुणवचनेभ्यः मतुपः लुकिष्टः इति गुणवचनेभ्यः मतुपः लुकिष्टः इति यत्र गुणवचनानि भवन्ति यदा शुक्लः कृष्णः इत्यादि गुणवचनेभ्यः मतुपः यः मतुप्रत्ययः भवति तस्य लुक् लोपः भवति लुकिष्टः लुक् लोपः भवति इत्यर्थः गुणे गुणवति च ये प्रसिद्धाः शुक्लादिशब्दाः ते एव गृह्यन्ते न तु रूपादिशब्दाः अपि अत्र तथा नास्ति वार्तिकमिदं गुणे गुणवति च प्रसिद्धाः शुक्लादिशब्दाः न तु गुण इत्यादि शब्दाः रूपादिशब्दानां गण गुणविशेषशब्दाः इति शुक्लादिशब्दाः इति मनोरमायाम् उल्लेखः कृतः अस्ति पश्यतु प्रसिद्धाः शुक्लादिशब्दाः एव गृह्यन्ते इति उक्तमस्ति अन्येषां शब्दानां ग्रहणं न भवति इति आचार्यस्य तत्र उल्लेखः कृतः मनोरमायाम् अग्रे तर्हि कथं भवति उदाहरणं किमस्ति शुक्लः पटः कृष्णः पटः इत्यादि उदाहरणानि भवन्ति पश्यतु शुक्लः गुणः अस्य अस्ति इति शुक्लः पटः तत्र शुक्लवान् इति प्रयोगः न भवति शुक्लशब्दात् शुक्लयुक्तपटः इत्यर्थे शुक्लशब्दात् मतुप् प्रत्ययः भवति तस्य मतुप् प्रत्ययस्य किं भवति मतुप् प्रत्ययस्य लुक् लोपः भवति तर्हि शुक्लः इत्येव रूपं भवति शुक्लः पटः शुक्लगुणाश्रयाभिन्नः पटः इति तस्य आशयः एवमेव कृष्णः पटः इति कृष्णः अग्रिमं सूत्रं तु अस्माभिः दृष्टं तत्र कानिचन एकम् उदाहरणम् अहम् उक्तवान् किं वान् इति उदाहरणम् उक्तवान् तत्र मकारान्तस्य उदाहरणमस्ति एवमेव अन्ये शब्दाः तत्र भवन्ति अवर्णस्य उदाहरणमस्ति विद्यावान् इति अवर्णात् ज्ञानवान् इति अवर्णस्य उदाहरणं ज्ञानवान् इति ज्ञानमत् तत्र अन्तिमवर्णः अकारः तस्मात् मतु प्रत्ययः तेन कारणेन तत्र मकारस्य स्थाने वकारादेशः भवति एवं ज्ञानवान्
इति रूपं भवति ज्ञानवान् अवर्णग्रहणेन आकारस्य अपि ग्रहणं भवति अवर्णग्रहणेन आकारस्यापि ग्रहणं भवति इति दर्शयितुं विद्यावान् इति उदाहरणं दत्तं तत्र विद्यावान् तत्र अकारान्तत्वं नास्ति आकारान्तत्वम् अस्ति परन्तु सूत्रे आकारग्रहणेन आकारस्यापि ग्रहणं भवेत् इति दर्शयितुं तत् अपरम् उदाहरणं दत्तं विद्यावान् विद्यावान् इति विद्या अस्य अस्मिन् वा अस्ति विद्या अस्य अस्मिन् वा अस्ति इत्यर्थे विद्यावान् विद्यामतुप् तत्र मकारस्य मकारादेशः पुनः मकारोपधस्य उदाहरणमस्ति लक्ष्मी लक्ष्मीवान् इति शब्दः लक्ष्मी इति शब्दः लक्ष्मी इति शब्दस्य अन्तिमवर्णः ईकारः ततः पूर्वतनवर्णः उपधा मकारः मकारः तर्हि मकारोपधस्य उदाहरणमस्ति एतत् लक्ष्मीवान् लक्ष्मी धनं लक्ष्मी इत्युक्ते धनम् इत्यर्थः लक्ष्मीः अस्य अस्ति इत्यर्थे लक्ष्मीवान् इति प्रयोगः लक्ष्मीमत् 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 इति भवति तर्हि तत्र मकारस्य वकारादेशः मकारोपधस्य उदाहरणम् एतत् अवर्णोपधस्य उदाहरणम् अपरमस्ति यशस्वी यशः अस्य अस्ति इति यशस् यशस्वान् इति उदाहरणं यशस्वान् यशस् इति शब्दः अन्तिमः वर्णः सकारः तस्य पूर्ववर्णः अकारः तर्हि अकारोपधः अकारोपधः अस्ति एषः सकारात् पूर्वम् अकारः यशस् यशस् यशः यशः अस्य अस्ति इति यशस् शब्दात् मतुप् प्रत्ययः अवर्णोपधः अस्ति अवर्णोपधः अस्ति इति कृत्वा यशस्मत् यशस्वान् इति रूपं भवति यशस्वान् इति रूपं भवति अस्तु पुनः किमस्ति भास्वान् इति उदाहरणमस्ति कान्तिमान् भाः आकारस्य उदाहरणं भाः अस्य सन्ति इति भास् भास् इति अस्ति भास् इति शब्दः भास् इति शब्दात् तत्र आकारः उपधायामस्ति अकार इव आकारस्यापि ग्रहणं भवति उपधायाम् इति दर्शयितुम् तत्र यदा अयवादिगणस्य यवादेस्तु न भवति यवादिगणपठितशब्देभ्यः तु एवं मकारस्य वकारादेशः न भवति यदा उदाहरणं पश्यतु यवमान् इति अस्ति यवमान् यवमत् तर्हि तत्र अकारान्तशब्दः अस्ति यव यव इति अकारान्तशब्दः अस्ति वस्तुतः यववान् इति भवितव्यमस्ति कारण अकारान्तशब्दः अस्ति परन्तु अत्र न भवति किमर्थं तत्र तस्य व्यावृत्तिः अस्ति यवादिगणपठितशब्दानां विषये अत्र मकारस्य वकारादेशः न भवति इत्यर्थः तेन यवमान् इति भवति यवमान् यवाः सन्ति अस्य यवाः सन्ति अस्य इत्यर्थे यवमान् इति भवति एवमेवं जमीन्दार् भूमिमान् भूमिमान् इति वदति भूमिः अस्य अस्ति इत्यर्थे भूमिमान् इति शब्दः अहं न जानामि अहं ह्यः उक्तवान् आसं न किम् अद्य सार्धषड्वादने वर्गः इति बहवः जनाः सप्तवादनानन्तरं वर्गम् आगतवन्तः अहं ह्यः उक्तवान् स्पष्टम् एते सर्वे निद्रान्तः इदानीम् उत्थितवन्तः वा अहम् उक्तवान् ह्यः मम सप्तवादने अहं कर्तुं न शक्नोमि मम समस्या भवति दूरवाण्याः कोलाहलः इदानीं मृणाल् इत्यादि मृणाल् किं विलम्बेन आगता
मृणाली। मम दूरवाणी समस्या अस्ति तर्हि अच्छा, तेन वा मम दोषः नास्ति खलु? न न मम दूरवाणी समस्या अस्ति। अच्छा, अस्तु, रैट् रैट् आन् एव रैट् न अस्तु भवति। अस्तु। न मम संशयः जातः। अहं कारणम् इदानीं दृष्टं तु बहवः दृश्यन्ते अत्र, पूर्वं तु कोऽपि नासीत्। आम्, अस्तु, चिन्ता नास्ति। अधिकविवरणं मया न कृतं, भवन्तः तद् द्रष्टुं शक्नुवन्ति। झयः इति अग्रिमं सूत्रम् समानमस्ति। झयन्तात् मतोः मस्य वः स्यात्। झयः, झय प्रत्याहारः, झयः मतोः वः पदस्य इति अनुवर्तते। मतोः इति अनुवर्तते, वः इति अनुवर्तते, पदस्य इति अनुवर्तते। अष्टमाध्यायस्य द्वितीयपादस्य दशमसूत्रे वयं स्मः इदानीं। तद् किञ्चित् द्रष्टव्यमस्ति, कारणं तद् प्रकरणं किञ्चित् भिन्नम्। एतत् सर्वं किञ्चित् प्रकरणं भिन्नं चलति। अर्थात् वयं पञ्चमाध्यायात् किञ्चित् कालात् पूर्वमेव निर्गताः। इदानीं वयं बहिरेव वयं भ्रमणं कुर्मः, कारणं तसौ मत्वर्थे इति प्रथमाध्यायस्य वस्तुतः तदस्य अस्मिन् इति मधुप् इति 5 to 94 वयं दृष्टवन्तः, 5 to 95 दृष्टवन्तः रसादिभ्यश्च इति। तदनन्तरं पुनः वयं बहिरागतवन्तः ततः। तदनन्तरं तसौ मत्वर्थे इति 1-4 इति सूत्रं चलति अभवत्, किञ्चित् द्रष्टव्यं। तदनन्तरं पुनः मादुपदायस्य मतोर्वा इति अष्टमाध्यायस्य सूत्रमस्ति। तदनन्तरं पुनः इदानीं झयः इति सूत्रमपि अष्टमाध्यायस्य अस्ति, अग्रिमसूत्रमपि अष्टमाध्यायस्य भवति। तदनन्तरं पुनः वयं द्वित्रिसूत्राणि सन्ति इतोपि, तदनन्तरमेव तत्र प्रतिगमनं भवति। झयः इति झयन्तात्, तर्हि स्पष्टं, तत्र किमपि वक्तव्यं नास्ति। उदाहरणं तत्र पश्यतु। अपदान्तत्वात् न जस्त्वं, विद्युत्वान् इति प्रयोगः। विद्युत्वान् इति कथं भवति? विद्युत् मत्, बिजलीवाला इति विद्युत् मत्, विद्युत् अस्य अस्ति, विद्युत् अस्य अस्ति इति विद्युत् मत्। तत्र भसज्ञा भवति। तत्र विद्युत् मत् इत्यत्र विद्युत् मत् इत्यत्र विद्युत् मत्, तत्र झयन्त शब्दः अस्ति, झय प्रत्याहारे अस्ति खलु तकारः, झय प्रत्याहारान्त शब्दः। तेन कारणेन तत्र किं भवति? मकारस्य वकारादेशः भवति। तर्हि विद्युत् वत्, विद्युत् वत्, तसौ मत्वर्थे से भसज्ञा, भसज्ञा भवति इति कृत्वा तस्य पदसंज्ञा न भवति। पदसंज्ञा नास्ति इति कृत्वा तत्र जलां जश्वन्ते इति सूत्रेण तस्य जस्त्वं न भवति। तस्मात् अन्यथा किं भवति? विद्युद्वान् इति भवितव्यमासीत्, विद्युद्वान् इति, तथा न भवति, विद्युत्वान् इत्येव भवति। किमर्थं? तत्र भसज्ञा अस्ति। भसज्ञा अस्ति इति आकटारात् एका संज्ञा इति वयं जानीमः। पदसंज्ञा अस्ति चेत् पुनः किं न भवति? तत्र पदसंज्ञा अस्ति, भसज्ञा अस्ति चेत् पदसंज्ञा न भवति, पदसंज्ञा न भवति, पदसंज्ञा न भवति इति कृत्वा तत्र जस्त्वं न भवति, तेन दकारः न भवति। विद्वत् अपदान्तत्वात् न जस्त्वम् इति, पदान्तत्वं न भवति, तत्र एवम् अर्थं नियमः। अस्तु, संज्ञायां मतोः मस्य वः स्यात्, मतोः वः पदस्य इति अनुवर्तते। सूत्रार्थः मतोः मस्य वः स्यात् इति। कदा? संज्ञायां, यत्र संज्ञार्थकः भवति, संज्ञायां प्रयोगः यत्र भवति तत्र किं भवति? संज्ञाप्रयोगः यत्र भवति तत्र मतः मकारस्य वकारादेशः भवति संज्ञाविषये।
संज्ञाविषये मतुपः मकारस्य वकारादेशः स्यात् इति। अहीवती इति उदाहरणम्। अहीवती अहीवती नदी, नद्यां बहवः सर्पाः सन्ति, तेन कारणेन तस्य नाम एव अहीवती इति जाता, नाम एव अभवत् अहीवती इति। तर्हि संज्ञार्थे अहीवती इति शब्दः तत्र पश्यतु। अहयः अस्य सन्ति, अहयः अस्य सन्ति इति, अहयः अस्य सन्ति इत्यर्थे साम्पों वाली नदी विशेष, तत्र यथाष्टं सर्पाः भवन्ति तस्यां नद्याम् इत्यर्थः। तर्हि तस्य संज्ञा एव अभवत् अहीवती इति। अहीवती इति अही इति शब्दः, अही शब्दात् मतुप्, अहीमत् संज्ञा अस्ति इति कृत्वा मकारस्य स्थाने बकारादेशः अनेन सूत्रेण अहीवत् इति अभवत्। अहीवत् तदनन्तरं स्त्रीत्व विवक्षायां ङीप अहीवती। अहि इति अस्ति, मुनि इति अस्ति। शरादीनां च इति एकं सूत्रमस्ति तत्र, तेन सूत्रेण अहि तथा मुनि एतयोः द्वयोः इकारस्य दीर्घः भवति। अहीवती मुनीवती इति दीर्घः, शरादित्वा दीर्घः इति। शरादिगणपठितशब्दाः सन्ति एते, तदेव शरादीनां च इति सूत्रम्। शरादीनां च इति सूत्रेण तत्र दीर्घः भवति। तेन अहीवत् अहीवत् अहीवती इति स्त्रीलिङ्गे स्त्रीप्रत्ययः। एवमेवं मुनयः अस्य सन्ति इत्यर्थे मुनीवती इति, तत्र नद्याः पार्श्वे यथेष्टं मुनयः निवसन्ति इति स्यात्। मुनीवती इति प्रयोगः भवति, मुनीवती इति प्रयोगः भवति। एवं शरादित्वा दीर्घः इति। अग्रिमं सूत्रं तत्र अस्ति, किञ्चित् दीर्घं सूत्रमस्ति, तस्य विवरणं पश्यामः। आसन्दीवदष्टीवत्, आसन्दीवत् अष्टीवत् चक्रीवत् कक्षीवत् द्रुमण्वत् चर्मण्वती इति। आसन्दीवदष्टीवत् चक्रीवत् कक्षीवत् द्रुमण्वत् चर्मण्वती इति तत्र सूत्रम्। षड् संज्ञायां निपात्यन्ते, षड् शब्दाः सन्ति। आसन्दीवत् अष्टीवत् चक्रीवत् कक्षीवत् द्रुमण्वत् चर्मण्वत् इति एते षड् संज्ञायां निपात्यन्ते। यदा आसनशब्दस्य स्थाने आसन्दी इति भवति, आसनशब्दस्य आसन्दीभावः, आसन्दीवान् ग्रामः, आसन्दीवान् ग्रामः इति। आसन्दीवान् ग्रामः तत्र आसनानि भवन्ति इति स्यात्, न जानामि। संज्ञा अस्ति, ग्रामस्य नाम अस्ति, तेन कारणेन तत्र अर्थविवरणस्य चिन्तनं न करणीयम्। अन्यत्र आसनवान् इति भवति। अस्ति शब्दस्य आष्ठीभावः, तर्हि आष्ठीवान् इति भवति संज्ञायाम्। अन्यथा अस्तिमान् इति भवति, अस्तिमान् इति भवति अन्यथा। चक्रशब्दस्य चक्रीभावः, चक्रीवान् नाम राजा, एकस्य नाम अस्ति, राज्ञः नाम अस्ति चक्रीवान्, चक्रीवान् नाम राजा। केवलं चक्रम् अस्य अस्ति इत्यर्थे चेत् चक्रवान् इति प्रयोगः भवति अन्यत्र। कक्षायाः सम्प्रसारणम्, कक्षा शब्दः, तस्मात् कक्षीवान्, कक्षीवान् नाम ऋषिः, अन्यत्र कक्षावान् इति भवति। एते सर्वे संज्ञायां निपात्यन्ते, कक्षा इति भवति अन्यत्र, अत्र चेत् ऋषिनाम अस्ति चेत् कक्षीवान् इति भवति। एवमेव लवणशब्दस्य रुमण् भावः, रुमण् इति आदेशः भवति।
तर्हि रुमण्वान् नाम पर्वतः, रुमण्वान् इति पर्वतप्रदेशः, रुमण्वान्। वस्तुतः लवणशब्दस्य रुमण् इति भावः, अन्यथा तु लवणवान् इत्यर्थः भवति। अन्यत्र सामान्यप्रयोगे तु लवणशब्दं लवणम् अस्य अस्ति इत्यर्थे लवणवान् इति प्रयोगः भवति। चर्मणः नलोपाभावः नत्वं च, चर्मणः नकारलोपः न भवति अत्र, अनन्तरं नत्वं च भवति। तर्हि चर्मण्वती नाम नदी, चर्मण्वती नाम नदी, तत्र चर्मवत्, चर्मवत् इति अन्यत्र, चर्मवत् इति अन्यत्र भवति। तर्हि एते सर्वे शब्दाः विशेषार्थे संज्ञायां निपात्यन्ते। आसन्दीवन्, आसन्दीवत्, आसन्दीवान्, आष्ठीवान्, चक्रीवान्, कक्षीवान्, रुमण्वान्। पश्यतु, रुमण्वान् इति प्रसिद्धमस्ति, तद् रुमण्वान् इति भागवते वा रामायणे वा कुत्रचित् रुमण्वान् इति, लवणवान् इति सामान्यं। चर्मण्वती नदी, तावदेव वक्तव्यमस्ति। उदन्वान् उदतौ च, उदन्वान् उदतौ च, एते सर्वे अष्टमाध्यायस्य उदकस्य उदन् भावः मतौ उदधौ संज्ञायां च इति। उदधौ संज्ञायाम् इत्यर्थः। किं भवति? उदधि तथा उदन्वान् संज्ञाविषये निपातितः भवन्ति। उदन्वान् इति शब्दः, अनन्तरं पुनः उदधि, उदधि तथा उदन्वान् निपात्यते। उदकस्य उदन् भावः मतौ उदधौ संज्ञायां च। उदन्, उदन्वान् इति प्रयोगः, उदन्वान् समुद्रः, ऋषिश्च, उभयतापि अस्ति, समुद्रः अपि अस्ति, ऋषिः अपि अस्ति, उदन्वान् इति। तत्र कथमस्ति? उदन्वान्, उदकानि सन्ति अत्र इत्यर्थे उदकशब्दात् मतुप्, उदकस्य ककारस्य स्थाने उदन् भावः, उदकशब्दस्य स्थाने उदन् भावः भवति। तर्हि उदन्मत्, पुनः मकारस्य मतौ उ, तत्र मकारस्य वकारादेशः, तर्हि किं भवति? उदन्वत्, उदन्वान् इति रूपं भवति। उदन्वान् नाम ऋषिः, उदन्वान् नाम ऋषिः इत्यर्थः। एकं सूत्रमपि पश्यामः, तत् केवलं रीडिङ्ग् एव अस्ति, अन्यत् किमपि नास्ति। राजन्वान्, राजन्वान् सौराज्ये, राजन्वान् सौराज्ये इति। राजन्वान् सौराज्ये इति पदस्य इत्यधिकारः तत्र एवं भवति। सुशोभनः राजा यस्य देशस्य सः सुराजा, तस्य, मनोरमायां पश्यतु एकवारं। सुशोभनः राजा यस्य देशस्य सः सुराजा, तस्य भावः सौराज्यम्। तस्मिन् अर्थे राजन् शब्दात् मधुपि माधुपदायाः इति वक्तुं सिद्धम्। नलोपाभावः निपात्यते, नलोपापात्य अभावः निपात्यते, तावदेव। तत्र राजन्वती भूः राजवान् इति अन्यत्र। तत्र किं भवति? राजन्वन् इति शब्दः, तत्र राजन् शब्दात् मधुपि माधुपदस्य वक्तुं सिद्धम्। तर्हि राजन्वती, नकारस्य लोपः न भवति तत्र। जनरली नकारलोपः भवति राजन् इत्यस्य, परन्तु अत्र न भवति। तेन राजन्वती, राजन्वती भूः इति प्रयोगः। उत्तमराज्येन युक्तः सुराजा भवति तस्मिन् राज्ये स्थाने, तादृशं भूमि, तत्र राजन्वती भू, तत् केवलं तस्मिन् अर्थे भवति। अन्यथा तु सामान्यमस्ति चेत् राजवान् इत्येव अर्थः।
राजवान् एव भवति सामान्यं। परन्तु सौराज्ये राजन्वती इति प्रयोगः भवति। राजन्वती इति प्रयोगः भवति। यत्र सौराज्यमस्ति, सौराज्यं नाम शोभनः राजा यस्मिन् राज्ये अस्ति तत् सौराज्यं। तादृशं राज्यं भूमि राजन्वती भूमि। सामान्य राजा भवति चेत् राजवान् इति तत्र प्रयोगः। एतावत्पर्यन्तम् अष्टमाध्यायस्य सूत्राणि आसन्। पुनः इतोपि अग्रे पञ्चमाध्यायस्य पुनः प्रकृतं वयम् अग्रिम प्रकृतम् अनुसरामः। परन्तु अद्य नास्ति, श्वः प्रकृतम् अनुसरामः। इदानीं वयम् अत्र तिष्ठामः।